రామ రామ జయ రాజా రామ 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 జయ సీతారాం రామ రామ జయ రాజా రామ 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 జయ సీతారాం. టుడే శ్రీమద్ వాల్మీకి రామాయణం సుందరకాండ పారాయణం 21st Sargam. Here this Srimad Valmiki sage says about the whenever Ravana comes nearer to Sita, Sita is discouraging her at his attitude, and his coming is not liked by Sita. So while during this discuss, that is in this Parayanam, if you are having any other sound, if you come to know any other sound, that means Sita Devi is showing her angriness to Ravana. Don't, he should not come nearer to me, like that. एकविंशः सर्गः रावणनिरस्करणम् दश्यदत्वशनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्दादीनश्वरादीनं प्रद्युवाच शनैश्वसः दुःखार्तारुदधिः सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोहा पतिमेव पतिव्रता दृढमन्द्रदः कृत्वा प्रत्युवाच सुस्मिता निवर्धय मनोमद्दः स्वजने क्रियतामनः न मां प्रार्थयितुं युग्धं सुसिद्धिमिव पापकृत् अकार्यं न मया कार्यमेकपत्न्या विगर्हितं कुलं सम्प्रदाभ्या पुण्यं कुले महति जातयाः एवमुक्त्वा तु वैदेही रावणं धं यशस्विनी राक्षसं पृष्ठतः कृत्वा भूयो वसनमब्रवीत् नाहमौभयिकी पार्या परभार्या सदीदवः साधु धर्ममवेक्षस्व साधु साधु व्रतं शरः यदा दवददान्येषां दारादश्य निचाचरः आत्मानम् उभमां कृत्वा स्वेषु धारेषु रम्यताम् अतुष्टं स्वेषु दारेषु सबलं सलितेन्द्रियं नयन्ति निगृति प्रज्ञां परदाराः पराभवम् इह सन्तो न वासन्ति सतो वा नानुवर्धसे तदा हि विपरीता दे बुद्धिचारवर्जिता वशो मिथ्या प्रणीदात्मा भद्यमुक्तं विचक्षणैः राक्षसाणमभवा यद्वंवान प्रतिमध्यसे अग्रदात्मानमासद्य राजननमदये रथं समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च ददेयं ध्वां समासाद्य लङ्कारत्नौघसङ्कुलाः अपराधादवैकस्य न शिरात् विनशिष्यति स्वकृतैर्हन्यमानस्य रावणदीर्घदर्शिनः अभिनन्दन्ति भूतानि विनाशे पापकर्मणः एवं त्वां पापकर्माणां वक्ष्यन्ति निगृता जनाः निश्चैदव्यसनं प्राप्तो रौद्रैद्येव हर्षिता सख्या वोभयितुं नाहमैश्वर्येण धनेन वा अनन्या राघवेणाहं भास्करेण प्रभायता उपदाय भुजं दश्य लोकनादस्य सद्घृतं कथं नामोपतास्यामि भुजमन्यस्य कश्यपचे
अहमौबयिकी भार्या दस्यैकवसुतापदे व्रस्तानस्य विप्रस्य विद्येव विदिदात्मनः साधु रावण रामेण मां समानय दुःखितां वने वासिदया सार्धं करेन्वेव गजाधिपं मित्रमौभैगं गर्धुं रामस्थानं वरीस्पदा वतं चाथिञ्चताकोरं द्वयासौ पुरुषर्षभः विदिदः स हि धर्मज्ञ शरणागतवत्सलः येन मैत्री भवतु ते यदि जीवतुमिच्छसि प्रसादयश्वध्वं सैनं शरणागतवत्सलं मां सास्मै प्रयतो भूत्वा निर्यातयितुमर्हसि एवं हिते भवेत् स्वस्ति सम्प्रदाय रघुत्तमे अन्यतां त्वं हि गुर्वाणो वतं प्राप्यसि रावणः वर्यजयेद् वज्रमुत्सृष्टं वर्जयेदन्धकच्छिरं त्वद्विधं तु न हर्षाङ्कृन्दोः लोकनाथः राघवः रामस्य धनुषः शब्दं श्रोष्यसि ध्वं महाश्वनं छदग्रदुविसृष्टस्य निर्घोषमसनेरिव इह शीघ्रं सुपर्वाणो ज्वलिताश्या इवेरगाः इषवो निबध्यन्ति रामलक्ष्मणलक्षिताः रक्षांसि परिनिघ्नन्दः पुर्यामास्यं समन्ददः असम्पादं करिष्यन्ति पतन्द गङ्गा वाससः राक्षसेन्द्रमहाशर्भान् स रामगरुडो महान् उद्धरिष्यति वेगेन वैनदेय इवोघरान् अबनेष्यति मां वर्धा द्वद्दः शीघ्रमरिद्दमः असूरेभ्यः श्रियं दीप्तां विष्णुस्त्रीप्रिवग्रमैः जनस्थाने हदस्थाने निहते रक्षसाम्भलेः असग्देन द्वया रक्षः कृतमेतदसाधुवैः आश्रमं दूतयोः शून्यं प्रविज्य नरसिंहयोः कोचरं गदयोर्भ्रात्रोपवनिता द्वातया अतमः न हि कन्दमुपाराज्य रामलक्ष्मणयोद्वयाः शक्यं सन्दुर्शने स्थातुं चुनाचार्धूलयोरिव दश्यते विग्रहे दाभ्यां युगग्रहणमस्थिरं वृद्रशैलेन्द्रबाहुभ्यां बाहोरेगस्य निग्रहः शिब्रं दवशनातो मे रामः सौमिद्रिनाशः धोयमस्मवनिवारित्य प्राणनादस्य ते चरैः गिरिं कुबेरस्य गतो अत वा आलयं शपां गतो वा वरुणस्य राज्ञः अशंचयं दाशरथेत् न मोक्षसे महाद्रुम कालहतो अचनेरिवः इति श्रीमद् रामायणे सुन्दरकाण्डे एकविंशः सर्गः. Thus, Srimad Valmiki Ramayana Sundarakanda, this is 21st Sargam, that is, whenever Ravana nearing to Sita, Sita Devi is going away. He is not responding his speech. That is the today's 35 slokams in this Parayanam, Sundarakanda Parayanam. This Sundarakanda Parayanam continues. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama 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 Ram. Jai Bol Anjaneya Swami ki Jai.